निर्विक्रमं कुरु सर्वकारेषु सर्वदा ॐ भद्रं कर्णे विशुनाम देवाः भद्रं पश्चिमाक्षीर्यच्राः स्थिरें नै तुष्ट्वा सस्तम्भिषेमदेवैक्रम्यदायुः ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पुरुषा विश्ववेदाः स्वस्ति न साक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः हरि ॐ ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिदं रमासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मा अववक्तारम् अवश्रोतारम्

सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि नैमिष्ठति सर्वं जगदिदं त्वयि प्रतेति तं भूमिरा भो नलो नीलो नमः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारसितोऽसि नित्यम् यात्मकः नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं चन्द्रमास्वरो गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपसितं तारेण एतत् कार अकार मध्यम अनुस्वारश्रात बिंदुत्म नागसन्धान संहिता सन्धि शणेश गणकृषिगायत्री छंदा गणपतिर्देता ओ गणपत नम एकतायमे वक्र वक्रतुण्डाय धीमे

आविर्भूत प्रकृते पुरुषात्म एवं ध्याती यो योगी योगिना वन नमो व्रातपते नमो गणपत नम प्रमद नमस्ते अस्तु लंबोदराय एकघ्ननाशिने शिवताय श्रीवरतमूर्त नमो नमः